तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्।
प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः
प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो
प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि
प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात् तन्नो तत्तः प्रचोदयात् ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो
तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्। ॐ दिगम्बराय विद्महे योगारूढाय धीमहि तन्नो तत्तः प्रचोदयात्। तन्नो तत्तः प्रचोदयात्।